दशमस्कन्धः अथैकविंशोऽध्यायः 21st chapter वेणुगीतम् श्रीशुक उवाच इत्थं शरत्स्वच्छजलम् पद्माकरसुगन्धिना यविशद्वायुना वातम् स गोपालकोऽच्युतः शुक उवाच कुसुमितवनराजिषुष्मिभृङ्ग कुलगुष्टसरस्वरिन्महीन्द्रम् मधुपतिरवगाह्य चारयन् गाः मधुपतिरवगाह्य चारयन् गाः सह पशुपालबलः चुपूज वेणुम् सुवितवनराजिषुष्मिभृङ्गद्विजकुलगुष्टसर सरिन्महीन्द्रम् तद्व्रजस्त्रिय आश्रुत्य वेणुगीतं स्मरोदयम् काश्चित् परोक्षं कृष्णस्य सखीभ्यो अन्ववर्णयन् तद्वर्णयितुमारब्धाः स्मरन्त्यः कृष्णचेष्टितम्
आशकन् स्मर वेगेन क्षिप्तमनसो नृप वर्हापीडं नटवर वपुः कर्णयोः कर्णिकारम् बिभ्रद्वास कनककपिशम् वैजयन्तीं च मालाम् रङ्गान् वेणोः अधरसुधया वृन्दारण्यं स्वपदरमणम् प्राविशद्गीतकीर्तिः अर्हापीडम् रन्ध्रान् वेणोः इति वेणुरवं राजन् सर्वभूतमनोहरम् श्रुत्वा व्रजस्त्रियः सर्वा वर्णयन्त्योभिरे